श्री श्रीनिवासस्तुतिः। राजोवाच दर्शनात्तव गोविन्द नाधिकं वर्तते हरे। त्वां वदन्ति सुराध्यक्षं वेदवेद्यं पुरातनम्। मुनयो मुनजश्रेष्ठा तच्छ्रुत्वा ह्यमिवागतः। स्वामिन्नच्युत गोविन्द पुराणपुरुषोत्तम। अप्राकृतशरीरोऽसि लीलामानुषविग्रहः। त्वामेव सृष्टिकरणे पालने हरणे हरे। कारणं प्रकृतेर्योनिं वदन्ति च मनीषिणः। जगदेकार्णवं कृत्वा भवानेकत्वमाप्य च। जीवकोटिधनं देव जठरे परिपूरयन्। क्रीडते रमया सार्धं रमणीयाङ्गविश्रमः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। त्वन्मुखात् विव्रणितयो बाहुभ्यां क्षत्रमण्डलम्। ऊरुभ्यामभवन् वैश्या पद्भ्यां शूद्रा प्रकीर्तिताः। प्रभुस्त्वं सर्वलोकानां देवानामपि योगिनाम्। अन्तःसृष्टिकरस्त्वं हि बहिःसृष्टिकरो भवान्। नमः श्रीवेङ्कटेशाय नमो ब्रह्मोदराय च। नमो नाथाय कान्ताय रमायाः पुण्यमूर्तये। नमः शान्ताय कृष्णाय नमस्तेऽद्भुतकर्मणे। अप्राकृतशरीराय श्रीनिवासाय ते नमः। अनन्तमूर्तये नित्यम् अनन्तशिरसे नमः। अनन्तभागवे श्रीमन् अनन्ताय नमो नमः। सरीसृपगिरीशाय परब्रह्मन् नमो नमः। इति श्रुत्वा श्रीनिवासं कमनीयकलेरवम् विरराम महाराज राजेन्द्रो रणकोविदः। स्तोत्रेणानेन सुप्रीतः तोण्डमानकृतेन च। सन्तुष्टः प्राग गोविन्दः श्रीमन्तं राजसत्तमम्। श्रीनिवासोवाच राजन् अलमलं स्तोत्रं कृतं परमपावनम्। अनेन स्तव राजेन मामर्चन्ति च ये जनाः। तेषां तु मम सालोक्यं भविष्यति न संशयः। इति श्रीवेङ्कटाचलमाहात्म्ये तोण्डमानकृत श्रीनिवासस्तुतिः सम्पूर्णम्।